श्री हनुमदष्टोत्तरशतनाम स्तोत्रम् यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्री हनुमते नमस्तस्मै महात्मने। हनुमान् वायुतनयः केसरी प्रियनन्दनः अंजनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमार्जितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगवर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्णः कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्व श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धो संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्धः लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिःस्वरः कपिप्रवीरसम्पूज्य मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषज इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं
समस्तयज्ञफलदां सर्वतीर्थफलप्रदां समस्तवेदफलदां सर्वदानफलप्रदां पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदाम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदं यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरी प्रियनन्दनः अंजनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमाजितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगवर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्णं कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्वं श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धु संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्धं लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिश्वरः कपिप्रवीरसम्पूज्यो मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषजम् इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं
मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदं यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरी प्रियनन्दनः अञ्जनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमाज्जितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगवर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्णं कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्व श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धो संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्धं लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिश्वरः कपिप्रवीरसम्पूज्य मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषज
इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदं यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरी प्रियनन्दनः अंजनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमाजितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगभर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्ण कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्व श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धु संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्ध लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिश्वरः कपिप्रवीरसम्पूज्य मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः
सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषजम् इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदं यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरी प्रियनन्दनः अञ्जनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमार्जितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगवर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्णं कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्वं श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धो संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्धं लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिश्वरः कपिप्रवीरसम्पूज्यो मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः
कुंभकर्णजयी शक्र शत्रुगर्वापहारकः संजीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषज इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदम् यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरी प्रियनन्दनः अंजनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमाजितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगभर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्ण कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्व श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धो संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्ध लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिश्वरः कपिप्रवीरसम्पूज्य मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त
नाशनो कंपनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषज इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदं यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरी प्रियनन्दनः अञ्जनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमार्जितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगवर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्णं कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्वं श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धो संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्ध लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिःस्वरः कपिप्रवीरसम्पूज्य
मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषज इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदं यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरी प्रियनन्दनः अञ्जनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमाज्जितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगवर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्ण कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्व श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धो संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः
अक्षराक्षस संहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्धं लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिश्वरः कपिप्रवीरसम्पूज्य मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषज इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदं यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरी प्रियनन्दनः अञ्जनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमाजितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगवर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्णं कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्वं श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धु संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त
मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्ध लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिःस्वरः कपिप्रवीरसम्पूज्यो मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषज इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदं यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरी प्रियनन्दनः अञ्जनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमाजितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगवर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्णं कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्व श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धो संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः
लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्धः लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिःस्वरः कपिप्रवीरसम्पूज्यो मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषज इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदं यस्य संस्मरणादेव पुरुषार्थचतुष्टयं लभ्यते श्रीहनुमते नमस्तस्मै महात्मने हनुमान् वायुतनयः केसरीप्रियनन्दनः अञ्जनानन्दनः श्रीमान् पिङ्गाक्षोमितविक्रमः सर्वलक्षणसम्पन्नः कल्याणगुणवारिधिः स्वर्णवर्णो महाकायो महावीर्यो महाद्युतिः महाबलो महोदार्यः सुग्रीवाभीष्टदायकः रामदासाग्रणीर्भक्त मनोरथ सुरद्रुमः अरिष्टध्वान्ततरणिः सर्वदोषविवर्जितः गोस्पदीकृतवाराशिः सीतादर्शनलालसः देवर्षिसंस्तुतश्चित्र करमाजितखगेश्वरः मनोजवो वायुजवो भगवान् प्लवगवर्षभः शूरप्रसूनाभिवृष्टः सिद्धगन्धर्वसेवितः दशयोजनविस्तीर्णं कायवानम्बराश्रयः महायोगी महोत्साहो महाबाहुः प्रतापवान् रामद्वेषी जनासाह्य
सञ्जनप्रियदर्शनः रामाङ्गुलीयवान् सर्वं श्रमहीनो जगत्पतिः मैनाकविप्रियः सिन्धो संस्तुतः कद्रुरक्षकः देवमानप्रदः साधुः सिंहिकावधपण्डितः लङ्किण्यभयदाता च सीताशोकविनाशनः जानकीप्रियसल्लापश्चूडामणिधरः कपिः दशाननवरच्छेत्ता मशकीकृतराक्षसः लङ्काभयङ्करः सप्त मन्त्रिपुत्रविनाशनः दुर्धर्षप्राणहर्ता च योपाक्ष्यवधकारकः विरूपाक्षान्तकारी च भासकर्णशिरोहरः प्रभासप्राणहर्ता च तृतीयांशविनाशनः अक्षराक्षससंहारी तृणीकृतदशाननः स्वपुच्छगाग्निर्दग्धः लङ्कापुरवरो व्ययः आनन्दवारिधिर्धन्यो मेघगम्भीरनिश्वरः कपिप्रवीरसम्पूज्यो मधुभक्षणतत्परः रामबाहो समाश्लिष्टो भविष्यच्चतुराननः सत्यलोकेश्वरः प्राणो विभीषणवरप्रदः धूम्राक्षप्राणहर्ता च कपिसैन्यविवर्धनः त्रिशीर्षान्तकरो मत्त नाशनो कम्पनान्तकः देवान्तकान्तकः शूरो युद्धोन्मत्तविनाशकः निकुम्भान्तकरः शत्रु सोदनः सुरवीक्षितः दशास्य गर्वहर्ता च लक्ष्मणप्राणदायकः कुम्भकर्णजयी शक्र शत्रुगर्वापहारकः सञ्जीवनाचलानेता मृगवानरजीवनः जाम्बवत्प्रियकृद्वीरः सुग्रीवाङ्गदसेवितः भरतप्रियसल्लापः सीताहारविराजितः रामेष्टः फल्गुनसखः शरण्यत्राणतत्परः उत्पत्तिस्थितिसंहारकर्ता किं पुरुषालयः वेदवेदाङ्गतत्त्वज्ञो भवरोगस्य भेषज इत्थं हनुमतः पुण्यं शतमष्टोत्तरं पठन् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां सुतार्थी लभते सुतं कीर्त्यर्थी लभते कीर्तिं मोक्षार्थी मोक्षमाप्नुयात् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् इदमायुष्करं धन्यं सर्वोपद्रवनाशनं सर्वशत्रुक्षयकरं सर्वपापप्रणाशनं समस्तयज्ञफलदं सर्वतीर्थफलप्रदं समस्तवेदफलदं सर्वदानफलप्रदं पठनीयं महत्पुण्यं सर्वसम्पत्समृद्धिदम् एवमष्टोत्तरशतं नामनं हनुमतो यतिः रघुप्रवीराभिधानः कृतवान् वाञ्छितार्थदम्।